श्रीगुरुभ्यो नमः। सर्वेभ्यः सुप्रभातम्। अद्यतनीय कक्षां प्रति सादरं स्वागतम्। आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुणम्। मातृश्यनोत्। श्री गुरुभ्यो नमः। प्रणामः सर्वेभ्यः। यः अस्माभिः किं चिन्तनं कृतम् इति चेत् द्वितीयं वार्तिकम् आरब्धं तस्य वृतोपदेशात् अन्यत्र वृतोपदेशः सवर्णग्रहणार्थः इति। अर्थात् अक्षरसमाम्नाय यः आकारः पठितः वर्तते तस्य वृतोपदेशः कृतः इति कृत्वा धात्वादिषु यः आकारः तस्यापि वृतत्वं वक्तव्यम्। कुतः किं प्रयोजनं तस्य इति चेत् सवर्णग्रहणमेव प्रयोजनं। सवर्णग्रहणार्थम् अन्येषामपि वृतोपदेशः कर्तव्यः इति चिन्तनं कृतम्। तत्र प्रदीपः पठितः। प्रदीपे अन्ते एकः आक्षेपः अपि कृतः आसीत्। आक्षेपः इत्युक्ते सर्वेषां धात्वादिषु विद्यमानानां सर्वेषामपि अकाराणाम् अनुकरणीभूतः अयम् अक्षरसमाम्नाये पठितः अकारः इति वदामः। तदा तस्य वृतोपदेशात् अन्येषामपि वृतत्वं सिद्ध्यति खलु इति चेत् न, तथा वक्तुं न शक्यते। कस्यचित् एकस्य अकारस्य अनुकरणं भवितुमर्हति, न तु सर्वेषामपि अकाराणाम्। अतः तदा इदं वार्तिकम् अपेक्षितमेव। अनेन वार्तिकेनैव सर्वेषामपि वृतत्वं साधनीयम् इति एतावत् चिन्तनं कृतम्। अत्र प्रश्नाः सन्ति वा? महोदये, अत्र अत्र वर्णसमाम्नाय दशायां तु विवृतोपदेशः अस्ति एवम् अकारस्य। अत्र प्रातिपदिकसंज्ञां प्राप्नोति, तत्तु वाक्यमस्ति किल इति अधीतम् अस्माभिः, यत् तद् वाक्यमस्ति। अतः एव सन्धि विवक्षा वर्तते। विभक्ति विवक्षा, अविवक्षायां तु विभक्तिप्रयोगः न कृतः इति। एवम् अर्थविवक्षा नास्ति। यद्यपि अर्थवत्वमस्ति तथापि तत्र अर्थः न विवक्षितः इति कृत्वा तस्य प्रातिपदिकसंज्ञा न भवति। आम्, यदि प्रातिपदिकसंज्ञा न, तर्हि विभक्त्युत्पत्तिरपि न भवति। न भवति। अस्तु, स्पष्टम्। तर्हि इदानीम् अग्रे गच्छामः। पठन्ति वा केऽपि? धात्वादिषु ज्ञापकेन विवृतत्वसाधकभाष्यम् आचार्यप्रवृत्तिर्ज्ञापयति इत्यतः पठनीयम्। स्क्रीन् न दृश्यते। आचार्य, हरि ओम्। स्क्रीन् शेर् न कृतम् इति चिन्तयामि। अपि च अन्यस्य कस्यापि ध्वनिरपि आयाति। केषाञ्चित् अन्म्यूट् अस्ति तत्र, ते म्यूट् कुर्वन्ति चेत् सम्यक् भवति वा इति। म्यूट् कुर्वन्तु। पठन्ति वा केऽपि इदानीम्? अस्तु। धात्वादिषु ज्ञापकेन विरुतत्वसाधकभाष्यम् आचार्यप्रवृत्तिर्ज्ञापयति भवत्याक्षरसमाम्नायिकेन धात्वादिस्थस्य ग्रहणम् इति। यत् अयम् अकः सवर्णदीर्घः इति प्रत्याहारे अकः ग्रहणं करोति, कथं कृत्वा ज्ञापकम्? न हि द्वयोः अक्षरसमाम्नायिकयोः युगपत् समवस्थानम् अस्ति। इदानीम् अनेन विषयेण किं साध्यते इति चेत् तत्र अक्षरसमाम्नाये विद्यमानः यः आकारः वर्तते तेनैव अकारेण, नाम तेन अकारेण
धात्वादिषु विद्यमानानाम् अकाराणामपि ग्रहणं भवति इति पाणिनेः सूत्रमेव तत्र ज्ञापकं वर्तते इति कृत्वा भवद्भिः इदानीं यद् वार्तिकम् उच्यमानं तद् वार्तिकं न अपेक्षितम् इति अनेन भाष्येन इदानीं साध्यते। किं भवद्भिः तस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः इति वार्तिकेन यः अर्थः साध्यमानः सः अर्थः तु पाणिनिना यद् अकस्सवर्णे दीर्घः इति सूत्रं कृतं तेनैव सूत्रेण ज्ञायते। अर्थात् तेन सूत्रेण किं ज्ञायते इत्युक्ते यः माहेश्वरसूत्रेषु अकारः पठितः तेन अकारेण धात्वादिषु यः अकारः वर्तते सः अपि गृहीतः भवति इति ज्ञायते। तर्हि पुनः कुतः वार्तिकम् अपेक्षितं, वार्तिकं न अपेक्षितम् इति एतेषाम् इदानीम् आशयः। अस्तु वा, अयं विषयः इदानीं तत्र उच्यते। तदेव तत्र उच्यते, पश्यन्तु, आचार्यप्रवृत्तिर्ज्ञापयति भवति अक्षरसमाम्नायिकेन धात्वादिस्थस्य ग्रहणमिति। एतावत् स्पष्टम्? तर्हि तत्र किम् आचार्यप्रवृत्तिः इत्युक्ते आचार्याणां सूत्रमित्यर्थः। किं सूत्रं तत् इति चेत् अकस्सवर्णे दीर्घः इति सूत्रं। कः अर्थः अकस्सवर्णे दीर्घः इति सूत्रस्य? वक्तुं शक्यते वा? अकः अकः अस्मिन् अक् प्रत्याहारे विद्यमानस्य परे यदि सवर्णे वर्णाः विद्यन्ते चेत् तर्हि दीर्घः आदिष्टः भवति। हा, अकः सवर्णे अचिपरे पूर्वपरयोः स्थाने दीर्घः एकादेशः विधीयते। पश्यन्तु, अत्र अकः इति अकस्सवर्णे दीर्घः इति सूत्रे अक् इति प्रत्याहारः गृहीतः। सम्यक् वा? तत् इत्युक्ते अक् इति विद्यमानः यः अकारः सः माहेश्वरसूत्रस्थः अकारः इति ज्ञायते। कथम् इत्युक्ते तत्र ककारचिह्नमस्ति इति कृत्वा। एवं वा? अकः इत्यत्र ककाररूपचिह्नेन अयं प्रत्याहारस्थः माहेश्वरसूत्रस्थः विवृतः आकारः इति ज्ञायते। अत्र सवर्णे अचिपरे दीर्घः उच्यमानः वर्तते। पश्यन्तु, अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण। तर्हि सावर्ण्यं तदा एव सिद्ध्यति यदा प्रयत्नतुल्यत्वं भवति। यथा इदानीं वयम् अस्य उदाहरणं पश्यामः चेत् फणी ईशः इति वर्तते। फणी ईशः इत्यत्र यौ इकारौ स्तः तयोः ईकारयोः विवृतः प्रयत्नः समानः अस्ति इत्यस्मात् तत्र किं भवति, सवर्णत्वं सिद्ध्यति इत्यतः फणी ईशः इति स्थिते अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण दीर्घ एकादेशे फणीशः इति रूपं सिद्ध्यति। सम्यक्? परन्तु अत्र इदानीं वक्तुं शक्यते वा तथा अकस्सवर्णे दीर्घः इत्यनेन प्रत्याहारस्थः यः आकारः सः विवृतः, धात्वादिषु पठितः यः सः संवृतः, तर्हि इदानीम् अनयोः सावर्ण्यं सिद्ध्यति वा? नास्ति। तर्हि अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण कथं सवर्णदीर्घः भवितुमर्हति? एकः अक्षरसमाम्नायिकस्थः आकारः एकः एव वर्तते। तर्हि सः पूर्वत्र इदानीं पूर्वपरयोः स्थाने खलु एकादेशः कर्तव्यः अस्ति अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण। सत्यं। तर्हि पूर्वत्र विद्यमानः यः आकारः सः प्रत्याहार माहेश्वरसूत्रस्थः, परे विद्यमानः यः सः तु धात्वादिषु विद्यमानः। तर्हि इदानीम् अनयोः प्रयत्नतुल्यत्वं नास्ति इति कृत्वा प्रयत्नतुल्यत्वाभावात् सवर्णत्वं वक्तुं न शक्यते। सवर्णत्वाभावे परे सवर्णः अच् न प्राप्यते इति कृत्वा अकस्सवर्णे दीर्घः इति सूत्रं पाणिनिना न कर्तव्यम् आसीत्। ज्ञायमानं वा? अवगतं खलु? अकस्सवर्णे दीर्घः इति न कर्तव्यमासीत्, यतः अकारः तावत् एकः एव विवृतः वर्तते। अन्येषाम् अकाराणां संवृतत्वम् अस्ति, विवृतत्वं नास्ति। तर्हि तेन किं सूत्रं कर्तव्यमासीत् इति वक्तुं शक्यते वा? अकस्सवर्णे दीर्घः इति तु न वक्तव्यं, यतः अकारद्वयमेव युगपद् इति वक्तव्यं। तर्हि किं वक्तव्यम्? अत्र आदौ परिवर्तनम् अति प्रतिपत्तिः न प्रतिपत्ति न भवति, सम्भवति। इकस्सवर्णे दीर्घः इति सूत्रं कर्तव्यमासीत् तेन।
किं कर्तव्यमासीत् इकस्सवर्णे दीर्घः इति सूत्रं कर्तव्यमासीत् कुतः इत्युक्ते इकारः तु सर्वेषाम् इकाराणां विवृतत्वमेव अस्ति खलु आम् अकारस्य विषये केवलं दोषः अयम् अस्तु अस्तु इकस्सवर्णे दीर्घः इति सूत्रे कृते इष्टं साधयितुं शक्यते स्म परन्तु इकस्सवर्णे दीर्घः इति सूत्रे कर्तव्ये सः किं करोति अकस्सवर्णे दीर्घः इति सूत्रं करोति तर्हि अकस्सवर्णे दीर्घः इति स्वीकृतं यत् तत्र सूत्रे अकः इति ग्रहणं तद्व्यर्थं स्यात् व्यर्थं सत् किं ज्ञापयति इत्युक्ते यः अक्षरसमाम्नायिकस्थः अकारः सः धात्वादिषु विद्यमानमपि अकारं गृह्णाति इति ज्ञापयति अन्यथा अतः अकस्सवर्णे सवर्णे दीर्घः इति दीर्घः सूत्रं तेनैव कर्तव्यम् आसीत् इति ज्ञापकेन प्रयुज्यमानं वा महोदय तर्हि एवम् अकस्सवर्णे दीर्घः इति सूत्रमेव तत्र ज्ञापकं कुत्र इत्युक्ते अक्षरसमाम्नायिकस्थः यः अकारः तेन धात्वादिषु विद्यमानोऽपि गृह्यते इत्यत्र अन्यथा परन्तु सवर्णः अकारः पूर्वं परे नैव कुत्रापि प्राप्यते परन्तु पूर्वम् अधीतं यदि अत्र व्यर्थम् अस्ति चेत् तर्हि ज्ञापकं भवितुम् अर्हति यदि एवं च तद्व्यर्थमेव जडित सत्यं सूत्रे व्यर्थमेव अकः इति यद् ग्रहणं क्रियमाणं तद्व्यर्थमेव कथं तस्य एवं व्यर्थत्वं वा वक्तव्यम् इति चेत् यदि यदि माहेश्वरसूत्रस्थेन अकारेण धात्वादिषु विद्यमानस्य ग्रहणं न स्यात् तर्हि आम् तद्व्यर्थम् आम् व्यर्थं सत् किं ज्ञापयति अक्षरसमाम्नायिकेन अकारेण धात्वादिषु विद्यमानस्य ग्रहणं भवति इति ज्ञापयति स्पष्टमेतावत् भाति एवं भाति महोदय स्पष्टमेव इतोपि एकवारम् अवलोकयन्तु यदि न ज्ञायते श्वः अनन्तरं पुनः प्रश्नः तदुपरि भवितुमर्हति अस्तु एकवारम् अहमिदानीं पङ्क्तिं पठामि यदि समन्वयः न भवति तर्हि प्रष्टुं शक्यते आचार्यप्रवृत्तिर्ज्ञापयति भवति अक्षरसमाम्नायिकेन धात्वादिस्थस्य ग्रहणमिति यदयम् अकस्सवर्णे दीर्घः इति प्रत्याहारे आकः ग्रहणं करोति कथं कृत्वा ज्ञापकम् न हि द्वयोः अक्षरसमाम्नायिकयोः युगपत् समवस्थानमस्ति लक्ष्ये कुत्रापि युगपत् अक्षरसमाम्नायिकस्थौ अक्षरसमाम्नायिके एकः एव अकारः अस्ति इति कृत्वा सः युगपत् उभयत्र कुत्रापि न उपलभ्यते इति कृत्वा सवर्णत्वं वक्तुं न शक्यते अतः सावर्ण्याभावात् तत्र किं न स्यात् सवर्णदीर्घः न स्यात् अतः किं ज्ञायते तेन तथापि अकः इति सूत्रे ग्रहणं कृतं तद् ज्ञापयति अक्षरसमाम्नायिकेन अकारेण धात्वादिषु विद्यमानः यः अकारः सोऽपि गृहीतः भवति इति एतावत् स्पष्टम् स्पष्टम् अग्रे प्रदीपं पठन्ति वा यदयम् इति पठतु भगिनि कृपया प्रदीपः यदयम् इति अत्र हि ककारेण चिह्नेन प्रत्याहारस्थः विवृतः निर्दिष्टः तेन च संवृतस्य अग्रहणे एकः सवर्णे इति वक्तव्यम् न हि द्वयोरिति यद्यप्येकः अपि विवृतः नास्ति तथापि किमस्ति द्व्यधिष्ठानत्वात् एकादेशस्य द्वयोः इत्युक्तम् इदानीं प्रतिपकारः अपि तमेव विषयं वदनस्ति तत्र पश्यन्तु अत्र हि ककारेण चिह्नेन अकस्सवर्णदीर्घः इत्यत्र अत्र इत्युक्ते अकस्सवर्णदीर्घः इत्यत्र ककारेण चिह्नेन सः अकारः यः वर्तते सः प्रत्याहारस्थः विवृतः अकारः इति ज्ञायते निर्दिष्टः तेन तर्हि किं न स्यात् यः धात्वादिषु विद्यमानः संवृतः तस्य ग्रहणं न स्यात् तर्हि पाणिनिना किं सूत्रं कर्तव्यमासीत् इति चेत् एकस्सवर्णे दीर्घः इति सूत्रं कर्तव्यम् आसीत् परन्तु तद् न कृतम् इति कृत्वा अत्र ज्ञायते अक्षरसमाम्नायिकेन अकारेण धात्वादिषु विद्यमानः यः अकारः सोऽपि गृहीतः भवति इति अस्तु वा तत्र पश्यन्तु अत्र हि ककारेण चिह्नेन प्रत्याहारस्थः विवृतः निर्दिष्टः तेन च
संवृतस्य अग्रहणे इकस्सवर्णे इति वक्तव्यम् इति उच्यते। अग्रे इदानीं पश्यन्तु मूले न हि द्वयोः अक्षरसमाम्नायिकयोः इति उक्तम्। अक्षरसमाम्नाये अकारद्वयं पठितमस्ति वा? न। तर्हि इदं कथं युज्यते न हि द्वयोः अक्षरसमाम्नायिकयोः इति? वक्तुं न शक्यते खलु? आम्। अतः तत्र उच्यते, तत्र द्वयोः इत्यनेन अक्षरसमाम्नायिकयोः इत्यर्थः अक्षरसमाम्नाये विद्यमानयोः अकारयोः इत्यर्थः न, अपि तु तत्र पूर्वपरयोः स्थाने खलु एकादेशः विधीयते। आम्। तर्हि यः एकादेशः तस्य अधिष्ठानम् अकारद्वयम्। अस्तु। एवम्। अतः अत्र किमुक्तम् इत्युक्ते द्व्यधिष्ठानत्वात् एकादेशः यः सः अधिष्ठानद्वयमादाय विधीयते इति कृत्वा तद्वयोः इति प्रयोगः कृतः। अस्तु। सम्यक् वा? तावता स्थानि अक्षरसमाम्नाये विद्यमान अतः स्थानिनौ अस्तु निर्दिष्टौ निर्दिष्टम् अस्तु। तदेव तत्र लिख्यते न हि द्वयोरिति। यद्यपि एकोऽपि विवृतः नास्ति तथापि द्व्यधिष्ठानत्वात् एकादेशस्य द्वयोः इत्युक्तम् इति वदति अतः। अस्तु स्पष्टम्? अग्रे महोदय, हा यदि सम्भवं चेत् वर्गान्ते निमेषद्वयं हिन्दीभाषायां किञ्चित् वक्तुं शक्यते चेत् वाक्यद्वयं परिमितं शक्यं वा? एवं साररूपेण वक्तुं शक्यते। हा, पङ्क्तिशः तु अर्थकथने क्लेशः एव पङ्क्तिशः न स्यात्। आवश्यकं, केवलं तत्र साररूपेण। अस्तु, एतावत् स्पष्टं खलु? आं महोदय। तर्हि अग्रिमं पठन्तु, तस्य अर्थं वदामि। न एतदस्ति ज्ञापकम् अस्ति ह्यन्यदेतस्य वचने प्रयोजनं किं यस्य अक्षरसमाम्नायिकेन ग्रहणमस्ति तदर्थमेतत् स्यात् खट्वाडकं मालाडकमिति सति प्रयोजनेन ज्ञापकं भवति, तस्मात् विवृतोपदेशः कर्तव्यः। इदानीं तर्हि एतैः यद् निरूपितम्, अर्थात् धात्वादिषु विद्यमानः यः अकारः सः अक्षरसमाम्नायिकेन अकारेण गृह्यते इति अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण ज्ञायते इति उक्तम् इदानीम्। अतः किं तेषाम् आशयः कः वर्तते अन्ततो गत्वा इत्युक्ते, भवद्भिः इदानीं यद् वार्तिकम् उच्यमानं खलु, तस्य वृतोपदेशात् अन्यत्रापि वृतोपदेशः इति तद् वार्तिकं न वक्तव्यम् इति इदानीं तेन तत्र साधितम्, एतावत्पर्यन्तं यद् निरूपितं तत्र। अस्तु, इदानीमतः तदुपरि कः आक्षेपः क्रियते इत्युक्ते, नास्ति अकस्सवर्णे दीर्घः इति सूत्रं तत्र ज्ञापकं भवितुं नार्हति, तस्य सूत्रस्य किञ्चित् प्रयोजनं वर्तते इति कृत्वा। सूत्रे यत् अकः इति दलग्रहणं कृतं तस्य किञ्चित् प्रयोजनमस्ति, अतः तद् न व्यर्थम्। यदि तद् व्यर्थं न, तर्हि तद् ज्ञापकमपि भवितुं नार्हति इति इतः परम् अग्रे निरूपणं क्रियते तत्र। नैतदस्ति ज्ञापकम्, अस्ति हि अन्यदेतस्य वचने प्रयोजनम्। एतस्य वचने इत्युक्ते अकस्सवर्णे दीर्घः इति वचने किञ्चित् प्रयोजनं वर्तते इत्यर्थः। कुत्र प्रयोजनमस्ति तस्य इति चेत्, इदानीम् एकम् उदाहरणं माला आढकम् इति वर्तते। अथवा मास्तु देवालयः इति सुकुर्वन्तु। देव आलयः देवालयः इति खलु? आम्। इदानीं पश्यन्तु, अकारस्य सवर्णः अच् परे यत्र प्राप्यते, अर्थात् यथा देव आलयः इति स्थिते देव इत्र विद्यमानः यः अकारः सः
प्रत्याहारस्थः आकारः सः कः विवृतः विवृतः। तस्य सवर्णः अच् परे वर्तते कुत्र आलयः इत्यत्र विद्यमानः आकारः आम् आकारस्य तु वृतः एव प्रयत्नः तर्हि अत्र इदानीं सवर्णदीर्घार्थं सूत्रे कृतं यत् अकः इति दलग्रहणं तद् सार्थकमेव तद् न व्यर्थम् ज्ञातम् आम् तर्हि तद् न व्यर्थं चेत् तत् कथं ज्ञापकं वा भवितुमर्हति प्रत्याहारस्थेन अकारेण धात्वादिस्तस्यापि अकारस्य ग्रहणं भवति इत्यत्र ज्ञापकं भवितुं नार्हति इति कृत्वा वार्तिकं वक्तव्यमेव अर्थात् वार्तिकेनैव अर्थः साधनीयः इति इतः परम् एतावत्पर्यन्तम् अत्र निरूपणं तैः कृतं पश्यन्तु पङ्क्तिं पठामि नैतदस्ति ज्ञापकम् अस्ति हि अन्यदेतस्य वचने प्रयोजनं किं किं तत् प्रयोजनम् इति चेत् यस्य अक्षरसमाम्नायिकेन ग्रहणमस्ति आकारस्य तदर्थमेतत् स्यात् तदर्थं किं स्यात् इदं सूत्रम् इदम् अस्मिन् सूत्रे अकः इति दलग्रहणं कृतम् इत्यर्थः उदाहरणं तत्र दर्शयन्ति खट्वा आढकं खट्वाढकं माला आढकं मालाढकम् इति सति प्रयोजनेन ज्ञापकं भवति अकः इति दलग्रहणस्य किञ्चित् प्रयोजनमस्ति अतः तद् न ज्ञापकम् तस्माद् वृतोपदेशः कर्तव्यः वार्तिकेन इत्यर्थः एतावत् स्पष्टम् आम् महोदय। प्रदीपस्य पङ्क्तिं पठन्ति वा नैतदिति पठतु महोदय। प्रदीपः नैतदिति अक् इति अकारेण विवृतेन दीर्घस्य विवृतस्य ग्रहणात् अज्ञापकम् इति अर्थः। अज्ञापकम् एतत् इत्यर्थः किम् अज्ञापकं सूत्रे यद् अकः इति दलग्रहणं कृतं तद् अज्ञापकं कुतः इति चेत् अक् इत्यत्र अकारः यः वर्तते सः विवृतः तेन विवृतेन अकारेण यः दीर्घः आकारः विवृतः वर्तते तस्य ग्रहणं भवति इति कृत्वा अकसवर्णे दीर्घः इति सूत्रे अकः इति दलग्रहणं कृतं तस्मात् तद् न व्यर्थं यदि व्यर्थं न चेत् तद् ज्ञापकमपि भवितुं नार्हति तस्मात् तस्य वृतोपदेशात् अन्यत्रापि वृतोपदेशः सवर्णग्रहणार्थः इति वार्तिकं यद्वर्तते तद्वार्तिकं वक्तव्यमेव तेन वार्तिकेनैव अर्थः साधनीयः इत्यर्थः महोदये एवं चेत् तर्हि अवगमनवेलायां तु नित्यं वार्तिकम् आश्रित्य एव कार्यं करणीयम् इति परिस्थितिः आपतति किल तर्हि नित्यं वार्तिकम् आश्रयणीयमिति नास्ति वार्तिकेन किं साध्यते एकः अर्थः केवलं कः धात्वादिषु यः आकारः वर्तते सः विवृतः इति केवलं ज्ञाप्यते तावदेव सम्यक् वा तावता सर्वेषां विवृतत्वं तर्हि सिद्धम् अनन्तरं पुनः यदा यदा अस्माभिः प्रक्रिया कृता तदा सर्वदापि तद् वक्तव्यमिति नास्ति पश्यन्तु एतोपि एकं वदामि इतोपि अयं विचारः न समाप्तः अन्ततो गत्वा किं साध्यते इति पश्यामः अस्तु अस्तु वार्तिकम् अपेक्षितं न वा इति किं साध्यते इति पश्यामः यद्यपि वार्तिकं स्वीक्रियते चेदपि दोषस्तु नास्ति अस्तु इति एतावत् पर्यन्तं यत् चिन्तितं तदादाय मया उच्यमानमस्ति अग्रे पश्यामः इतोपि किं भवति इति अस्तु एतावत् स्पष्टं वा अत्र किमपि प्रष्टव्यमस्ति वा स्पष्टम् एतावत् भवतु अग्रिमः अन्यः विचारः आरभ्यते अन्यः विचारः अस्तु वस्तुतः अयं विचारः समाप्तः अत्र तर्हि वार्तिकं वक्तव्यमेव इति स्थितम् अयं विचारः समाप्तः इति तथा न समाप्तः अग्रे इतोपि आगच्छत्यपि अस्तु अग्रिमकक्षायां पश्यामः एतावत्पर्यन्तं किं चिन्तनं कृतमिति वाक्यद्वयेन वदामि अब तक हमने ये चिंतन किया है अकस्वर्णे दीर्घा ये जो सूत्र है उसमें जो अक प्रत्याहार का ग्रहण किया है वो उसमें
अकार चिन्ह चिन्ह वहां पे है, इसलिए हमें क्या समझ में आता है, ये जो अकार है वो अकार अक्षर समाम्नाय में जो जो पढ़ा हुआ अकार है वो अकार है, ये हमें समझ में आता है। ठीक है। जी। हम्म। अगर जो अक्षर समाम्नाय के आकार, जो अक्षर समाम्नाय में जो आकार पढ़ा है उस आकार से धात्वादि में जो आकार है उसका ग्रहण यदि नहीं होता तो इस सूत्र में अक इसका ग्रहण नहीं करना था, बल्कि इक सवर्णे दीर्घ सूत्र वहां पे पाणिनि को ऐसा सूत्र करना था, लेकिन पाणिनि ने ये नहीं किया है। तो इससे हमें क्या समझ में आएगा कि जो अक्षर समाम्नाय का जो आकार है उस आकार से धात्वादि का जो आकार है उसका ग्रहण होता है, ये मालूम पड़ेगा इससे। ठीक है। इतना जब जी। बोला तो आगे फिर उसके ऊपर प्रश्न किया है, नहीं अकस्वर्णे दीर्घ, इस सूत्र में जो अकह पद का ग्रहण किया है वो वहां पे ज्ञापक नहीं हो सकता, क्योंकि उसका कुछ उसमें क्षम्यता, उसका वहां पे कुछ प्रयोजन है। क्या प्रयोजन है? जैसे कि खट्वा आढ़कम, माला आढ़कम और देव आलयः, ये जो उदाहरण है उसमें जहां पे आकार का सवर्ण आकार जहां पे मिलता है वहां पे क्या होता है, अकस्वर्णे दीर्घ, इस सूत्र से सवर्ण दीर्घ होता है, इसलिए सूत्र में किया जो अकह ग्रहण है वो वहां पे सार्थक है, इसलिए वो व्यर्थ नहीं हो सकता। अगर वो व्यर्थ नहीं है तो क्या उससे कुछ ज्ञापक भी हम नहीं बोल सकते। इसलिए जो वार्तिक पढ़ा है तस्य वृतोपदेशात अन्यत्रापि वृतोपदेशः, ये जो वार्तिक पढ़ा है उस वार्तिक से ही अर्थ का साधन करना है। यहाँ तक हमने अभी विचार किया है। धन्यवाद। कभी कभी हिंदी में बोलने में दिक्कत आती है, क्योंकि हम यहाँ पे हिंदी में बात नहीं करते हैं, बहुत कम करते हैं। हाँ, संस्कृत में ही करते हैं ज्यादा, इसलिए बीच में संस्कृत का ही पद आता है। परन्तु स्पष्टमेव अस्ति महोदय। एकम् धन्यवादः इति भावयामि। प्रयासाय। अस्तु, यदि अत्र प्रश्नाः न सन्ति तर्हि समापयामः। समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्।